अनेन यज्ञमायजन्त देवाः तानि धर्माणि प्रथमान्यासन्न देहनागमहिमानन्दते प्रपूर्वे चाद्यसन्त देवाः यदान्तानं प्रवेशयामि सर्वपापविनाशिन्येन सकलसम्पन्नधारिण्येन पद्मगन्धिनेन सर्वज्ञक्लेशतंसिन्येन हेममालिन्येन विश्वमूर्तेन अग्निकल्पेन पुण्डरीकाक्षे महाशक्तेन बुद्धेन भूतेश्वरेण महाशक्तेन भूतेश्वरेण सत्यभक्तेन न्यायेन धनधान्यनिधेन कायकृत्यमन्तचित्यमन्तगुणरूपेण स्थिरराजेश्वरेण श्रीराजराजेश्वरी देवदेव्यै नमः नानाविधपरिमलपत्रपुष्पान् समर्पयामि अस्य श्री ललितादिव्यसहस्रनामस्तोत्र महामाला महामन्त्रस्य पश्चिम्यादिवाद्यवता ऋषि अनुष्ठुचन्दः श्री ललिता पराभट्टारिका महात्रिपुरसुन्दरी देवता ऐं बीजं क्लीं शक्तिः स्वाहा कीलकं मम चतुर्वेदबलपुरुषार्थसिद्ध्यर्थं यदा शक्ति ललिता सहस्रनामपारायणं च करिष्ये पुष्पबाणचापम् भगे देवी नारायणी नमोस्तुते आनीराजनं समर्पयामि।